वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मित्राणि सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एषा अस्ति पञ्चदशी कक्षा। पूर्वतनकक्षायां वयं केषाञ्चित् दोषाणां विषये चिन्तनं कुर्वन्तः आस्म। विशिष्य वृद्धाप्यशब्दः परिशीलितः। गच्छता कालेन गोविन्दः वृद्धाप्यम् आप्तवान् इति न वक्तव्यम्, वार्धकम् आप्तवान् अथवा वार्धक्यम् आप्तवान् इति प्रयोगः करणीयः इति चिन्तितवन्तः पूर्वतने सत्रे। अद्य ततः अग्रिमाणि वाक्यानि परिशीलयामः। शुद्धिकौमुदी पुस्तके पृष्ठसङ्ख्या अस्ति 49, 49तमं पृष्ठम्। अग्रे वृद्धाप्यस्य अनन्तरमस्ति केरलेषु सर्वे अक्षरस्थाः एव। केरले अत्यन्तम् उत्तमा शिक्षणव्यवस्था अस्ति। ग्रामे ग्रामे विद्यालयाः सन्ति, सर्वे पठितवन्तः भवन्ति। तस्मात् कारणात् एतादृशं वाक्यं श्रूयते, केरलेषु सर्वे अक्षरज्ञाः एव। किन्तु एषः प्रयोगः दुष्टः अस्ति। तर्हि किं वक्तव्यम् इति चेत् अक्षरज्ञाः एव इति वक्तव्यम्। केरलेषु सर्वे अक्षरज्ञाः एव, न तु अक्षरस्थाः, अक्षरज्ञाः एव अथवा साक्षराः एव इति वा प्रयोक्तव्यम्। केरले सर्वेपि साक्षराः इत्युक्ते सर्वेपि अक्षरं जानन्ति इत्येव अर्थः, सः एव अर्थः। साक्षरशब्दः संस्कृते अन्यत्रापि प्रयुक्तः अस्ति एव। साक्षरा विपरीताश्चेत् राक्षसा एव केवलम् इत्यादिषु साक्षरशब्दः अस्ति एव। अतः केरलेषु सर्वेपि साक्षराः एव इति कथयितुं शक्यते, अथवा अक्षरज्ञाः इति वा वक्तुं शक्यते। ग्रन्थकारः लिखति, यः अक्षरे तिष्ठति सः अक्षरस्थः स्यात्। वयं यद् लिखामः तत्र यानि अक्षराणि भवन्ति तेषु अक्षरेषु कोऽपि न तिष्ठति। वयं किं वदामः इति चेत्, अस्माकं संस्कृतभारत्याः अन्ताराष्ट्रीयः कार्यालयः यः बेङ्गळूरुनगरे अस्ति, तस्य नाम अक्षरम् इत्येव वयं कृतवन्तः स्मः। अतः तत्र ये तिष्ठन्ति ते अक्षरस्थाः। अस्य ग्रन्थस्य लेखकः जनार्दन हेगडे महोदयः अक्षरे तिष्ठति, अतः सः अक्षरस्थः। अतः तथा प्रयोगः कर्तुं शक्यते। यः अक्षरे तिष्ठति सः अक्षरस्थः स्यात्। किन्तु अत्र नाम अस्मिन् वाक्ये केरलेषु सर्वे अक्षरस्थाः एव इत्यस्मिन् वाक्ये अक्षरज्ञता अपेक्ष्यते। केरले ये निवसन्ति ते सर्वेपि अक्षरज्ञाः सन्ति, अक्षरज्ञत्वम् अपेक्षितमस्ति। तस्मिन् अर्थे अक्षरस्थाः इति प्रयोगः न उचितः। अतः अक्षरज्ञाः इति प्रयोगः करणीयः।
साक्षरः इत्यस्यापि सः एव अर्थः। अतः वाक्यप्रयोगे केरले सर्वे साक्षराः एव अथवा केरले सर्वे अक्षरज्ञाः एव। वाक्ये तु केरलेषु इत्यस्ति। सामान्यतः देशवाचकशब्दानां बहुवचनेपि प्रयोगः अस्ति। अतः केरले इत्यपि शुद्धं, केरलेषु इत्यपि शुद्धं। कर्णाटके अक्षरम् अस्ति, कर्णाटकेषु अक्षरम् अस्ति, उभयतापि शुद्धमेव। एवं अक्षरस्थ शब्दविषयकं चिन्तनम्। अनन्तरमस्ति वाक्यम्, अध्यक्षभाषणं श्रुत्वा सर्वे सभिकाः करताडनं कृतवन्तः। हस्ततालिका करताडनम् इति वदामः। अध्यक्षस्य भाषणं श्रुत्वा सर्वेपि सभिकाः करताडनं कृतवन्तः। अत्र सभिकाः इति शब्दस्य प्रयोगः कृतः अस्ति, किन्तु तथा न करणीयम्। किमर्थम् इति चेत् अन्यः अर्थः सिद्ध्यति। अतः अत्र कथं वक्तव्यम् इति चेत् सभ्याः इति वक्तव्यम्। सभायां ये भवन्ति ते इत्यर्थः अत्र अपेक्षितः। इदानीं कश्चन कार्यक्रमः प्रवर्तमानः भवति, सम्भाषणशिबिरस्य समारोपकार्यक्रमः स्यात्, अन्यः कोऽपि कार्यक्रमः स्यात्। तस्यां सभायां बहवः भवन्ति, ते सर्वेपि इति वक्तव्यं। तदर्थं वक्ता इदानीं सभिकाः इति वाक्यप्रयोगं कृतवान् अस्ति, शब्दप्रयोगं कृतवान् अस्ति। न वक्तव्यम्। सभायां ये भवन्ति इत्यर्थः अत्र अपेक्षितः। सभायां साधवः सभ्याः भवन्ति। साधवः सभ्याः। तर्हि सभिकशब्दः नास्ति किम् इति पृच्छ्यते चेत् सभिकशब्दोऽपि अस्ति, किन्तु तस्य अर्थः भिन्नः। सभिकाः नाम द्यूतकाराः। ये द्यूतक्रीडां कुर्वन्ति ते उच्यन्ते सभिकाः। तथा हि कोशः सभिकाः द्यूतकारकाः इति अमरकोशः वदति। तर्हि सभिकशब्दस्य द्यूतकारः इति। तत्र सभा नाम द्यूतस्थानम् अपि। सभाशब्दस्य कार्यक्रमस्य स्थानं सभा इति प्रयोगः अस्ति एव। तत्र सभिकशब्दः यत्र अस्ति तत्र विद्यमान सभाशब्दस्य अर्थः द्यूतस्थानं। यत्र द्यूतक्रीडा प्रवर्तते तद् स्थानं सभा इति कथ्यते। सभा द्यूतम् आश्रयत्वेन अस्य अस्ति इति सभिकाः। एवं सभिकाः भवन्ति द्यूतकाराः। तर्हि सभायां ये भवन्ति ते तु भवन्ति सभ्याः। सभायां ये भवन्ति ते सभ्याः। अन्योपि शब्दः अस्ति, सभासदः इति शब्दः अस्ति, किन्तु स्मर्तव्यं सः शब्दः दकारान्तः। सभासत्, सभासदौ, सभासदः। अतः कार्यक्रमे बहवः सभासदः आसन् इति वक्तव्यं, सभ्याः आसन् इति वक्तव्यं, न तु सभिकाः। सभासत् शब्दः इदानीम् उच्चारितः। सभासदः सभास्ताराः सभ्याः सामाजिकाश्च ते इति अमरकोशः। एतेषां सर्वेषाम् अर्थः समानः,
के इति चेत् सभासदः, सभास्ताराः, सभ्याः, सामाजिकाः, एवं चत्वारः शब्दाः सन्ति। वयं यं कमपि शब्दम् उपयोक्तुं शक्नुमः, किन्तु वयं सामान्यतः सरलसंस्कृतेन वदामः। एकस्मिन् अर्थे एकस्य एव शब्दस्य प्रयोगः भवतु इति वयं चिन्तयामः। अतः वयं सामान्यतः सभ्याः इत्येव शब्दं स्वीकर्तुं शक्नुमः। कार्यक्रमे 50 जनाः सभ्याः आसन्, एवं वाक्यप्रयोगं कर्तुं शक्नुमः। केचन विद्वांसः भवन्ति, ते तु विशिष्य सभास्तारशब्दस्य प्रयोगं कुर्वन्ति। सभास्ताराः सर्वेपि विस्मिताः अभवन्। अर्थः समानः, तस्यापि प्रयोगः कर्तुं शक्यते एव। अतः सभ्यसभिकयोः अर्थभेदं मनसि निधाय शब्दप्रयोगः करणीयः। अन्यथा सम्मानयोग्याः सभ्याः सभिकशब्दप्रयोगेण निन्दिताः स्युः। संस्कृतभारत्या महान् कश्चन कार्यक्रमः आयोजितः आसीत्। तत्र 100 जनाः सभिकाः समुपस्थिताः इति वदामश्चेत् कः अर्थः सिद्ध्यति? 100 जनाः द्यूतकाराः समुपस्थिताः इति अर्थः सिद्धः भवति। अतः अत्यन्तं जागरूकतया कार्यक्रमे 100 सभ्याः भागं गृहीतवन्तः, तथा प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति। मध्ये मदीयम् एकं वाक्यं वक्तुम् इच्छामि। अत्र प्रायः देशस्य विविधभागेषु ये दोषाः सम्भवन्ति तेषां सर्वेषामपि संग्रहणं कृतमस्ति। अतः एषः दोषः उत्तरभारते अधिकतया श्रूयते, एषः दोषः दक्षिणभारते अधिकतया श्रूयते, तथा बहुचिन्तनम् अस्माभिः करणीयं नास्ति। यत्र कुत्रापि श्रूयतां नाम दोषः दोषः एव, तस्य परिष्कारार्थम् अस्माभिः प्रयत्नः करणीयः अस्ति। इदानीम् एतद्वाक्यमस्ति। सम्भवतः सः अद्य न आगच्छति। काचित् गोष्ठी करणीया इति निश्चयः कृतः अस्ति। सर्वे उपस्थिताः, किन्तु महेशनामकः कश्चित् इतोपि नागतः। तदा कश्चित् वदन् अस्ति, सम्भवतः सः अद्य न आगच्छति। एवं वाक्यप्रयोगः न करणीयः। प्रायः अथवा प्रायशः सः अद्य नागच्छति। प्रायः नागच्छति अथवा प्रायशः न आगच्छति, एवं प्रयोक्तव्यम्। किमर्थम् इति चेत् सम्भवपदस्य उत्पत्त्यादयः अर्थाः सन्ति। कालिदासमहाकवेः महाकाव्यमस्ति कुमारसम्भवम्, यत्र भगवतः कुमारस्य उत्पत्तिः अस्ति, सा कथा वर्णिता अस्ति। तद् कुमारसम्भवम्। तत्र सम्भवशब्दस्य प्रयोगः अस्ति। तत्सम्भवपदस्य उत्पत्त्यादयः अर्थाः। तथा हि कोशः सम्भवो जनने हेतौ मेलके चारुजन्मनि आधेयस्याधारानातिरिक्तत्वे समयेऽपि च इति। ते च अर्थाः अत्र न अभिप्रेताः। प्रायः, प्रायशः, प्रायेण इत्यादयः शब्दाः अपेक्षितम् अर्थं गमयन्ति। तस्मात् कारणात् अस्मिन् अर्थे तु
संभवतः इति अर्थः न सिद्ध्यति एव। अतः अस्मिन् अर्थे तु अस्माभिः प्रायः, प्रायशः, प्रायेण इत्यस्य एव प्रयोगः करणीयः भवति। अनन्तरमस्ति तर्हि वाक्यं कथं वक्तव्यं? प्रायः महेशः अद्य नागच्छति, अथवा प्रायशः महेशः अद्य नागच्छति, अथवा प्रायेण महेशः अद्य नागच्छति इति वाक्यप्रयोगः भवितुमर्हति, न तु सम्भवतः। अनन्तरम् अग्रिमं वाक्यमस्ति सभायाम् अनुमानतः 300 जनाः आसन्। कश्चन कार्यक्रमः आयोजितः आसीत्, बहवः तत्र सम्मिलिताः। अनन्तरं सः सभायाः इतिवृत्तं वदति। सभायां कति जनाः उपस्थिताः इति प्रश्नः क्रियते। तदा सः वदति सभायाम् अनुमानतः 300 जनाः आसन्। अत्रापि प्रायः, प्रायेण, प्रायशः इत्यादिषु अन्यतमः शब्दः प्रयोक्तव्यः। अनुमानतः इति शब्दस्य प्रयोगः न करणीयः। किमर्थम् इति चेत् अनुमानतः इत्येषः शब्दः अपेक्षितम् अर्थं गमयितुम् असमर्थः। तत्र कियन्तः जनाः आसन् इति चेत् इदानीं 300 इति या संख्या उक्ता अस्ति ततः किञ्चित् न्यूनाः अथवा किञ्चित् अधिकाः इति वक्तव्यं। तदर्थं सः वदन् अस्ति अनुमानतः 300 जनाः, किन्तु अपेक्षितम् अर्थं सः शब्दः न ददाति। अनुमानतः इत्येषः शब्दः अपेक्षितम् अर्थं गमयितुम् असमर्थः। तर्हि अनुमानशब्दस्य कः अर्थः? अनुमते, अनुमितेः करणं नाम हेतुः अनुमानं। न्यायशास्त्रे अनुमितिकरणम् अनुमानम् इति वदन्ति। इत्युक्ते अनुमानम् इत्येतत् तर्कशास्त्रीयं पारिभाषिकं किञ्चन पदम् अनुमानम् इत्येतत्। पर्वतो वह्निमान् धूमात् एतदेकम् अनुमानमस्ति। पर्वतः वह्निमान् अस्ति, धूमात् एतदेकम् अनुमानमस्ति। अतः अनुमानम् इत्येतत् तर्कशास्त्रीयं पारिभाषिकं किञ्चन पदम् अस्ति। अनुमानपदस्य यः अर्थः सः अत्र नाम कार्यक्रमे अनुमानतः 300 जनाः उपस्थिताः आसन् इति वाक्यमस्ति किल, तत्र सः अर्थः अभिप्रेतः नास्ति। तस्मात् कारणात् तस्य शब्दस्य परिहारः करणीयः। प्रायः 300 जनाः, प्रायशः 300 जनाः, प्रायेण 300 जनाः उपस्थिताः आसन्, एवं वाक्यप्रयोगः करणीयः। अनन्तरं वाक्यमस्ति, तत्रापि अनुमानशब्दः अस्ति। अहम् अनुमानं करोमि यत्, अहम् अनुमानं करोमि यत् इत्युक्ते अत्रापि अहम् ऊहां करोमि यत् इति वा, अहं चिन्तयामि यत् इति वा, अहं तर्कयामि यत् इत्येवं वा स्यात् वाक्यस्य आनुपूर्वी। अहम् अनुमानं करोमि इति न वक्तव्यम्। अहम् ऊहां करोमि, अहं तर्कं करोमि, अहं चिन्तयामि, एवं वाक्यस्य प्रयोगः करणीयः। अनुमानपदस्य अर्थः पूर्वं विवृतः एव। तादृशः अर्थः अत्र न अपेक्षितः। न हि अत्र
हेत्वादिकं दृष्ट्वा व्याप्तिज्ञानपुरस्सरं पक्षे किमपि निश्चीयते। अनुमानम् इति यदस्ति तत्र किं किं भवति इति चेत् हेतुः भवति, व्याप्तिज्ञानम् अपेक्षितं भवति, पक्षः भवति, तत्र कस्यचित् निश्चयः भवति। तादृशं किमपि अत्र नास्ति। न हि अत्र हेत्वादिकं दृष्ट्वा व्याप्तिज्ञानपुरस्सरं पक्षे किमपि निश्चीयते, अनुमाने तत् क्रियते। ऊह्यते, तर्क्यते, चिन्त्यते वा, ऊहा क्रियते केवलम्। अहम् ऊहां करोमि यत् अग्रे एवं भवितुम् अर्हति, अहम् ऊहां करोमि, मया ऊह्यते अथवा मया तर्क्यते, अथवा कर्तरिप्रयोगः चेत् अहम् ऊहां करोमि अथवा अहम् ऊहे, अहं तर्कयामि, अहं चिन्तयामि, एवमेव प्रयोगः करणीयः। अतः तदनुगुणमेव वाक्यं रचनीयम्। अहम् अनुमानं करोमि यत् इति वा, अहम् अनुमिनोमि यत् इति वा वाक्यस्य प्रयोगः न करणीयः एतादृशेषु प्रसङ्गेषु। अग्रिमं वाक्यमस्ति। किमपि कार्यं कर्तुं कश्चन प्रवृत्तः भवति, अहम् एकः एव कर्तुं न शक्नोमि इत्येतस्य भानं भवति, तदा सः एतस्य वाक्यस्य प्रयोगं करोति। कृपया मम सहायं करोतु मित्र। हे मित्र, कृपया मम सहायं करोतु। अत्र साहाय्यं करोतु इति प्रयोक्तव्यं। सहायं करोतु इति न साहाय्यं करोतु इति प्रयोक्तव्यं। किमर्थम् इति चेत् सहायः नाम सः कर्ता, सः अयते इति सहायः। यः अस्माभिः सह गच्छति सः उच्यते सहायः। सहायः नाम सः कर्ता, सहैव स्थितः वा। एतस्मिन्नेव वाक्ये सहायस्य भावः कर्म वा अपेक्षितम्। भवान् मम साहाय्यं करोतु इति वक्तुं सः इच्छति। इत्युक्ते पार्श्वे यः भवति सः यत् कार्यं करोति तत् कार्यं भवता करणीयं। किं वक्तुम् इष्टं तेन इति चेत् भवता साहाय्यं करणीयम् इति वक्तुम् इष्टमस्ति। तस्मिन्नर्थे शनि प्रत्ययः, सहाय शब्दात् शनि प्रत्ययः भवति, ततः साहाय्यम् इति रूपं सिद्धं भवति। अतः एतादृशेषु अवसरेषु मित्रम् उद्दिश्य कथं प्रार्थना करणीया इति चेत्, हे मित्र, भवता मम साहाय्यं करणीयम्। भवान् मम साहाय्यं करोतु, न तु सहायं करोतु। तस्य शब्दस्य एव अन्यत् किञ्चन रूपमस्ति। एषः मम साहाय्यकः। पार्श्वे कश्चन जनः भवति, असिस्टेण्ट् इत्यर्थे। तस्य परिचयं कारयन्तः वदामः, अमुकः मम साहाय्यकः अस्ति इति। अत्रापि दोषः अस्ति। सहायकः इति वक्तव्यम्। एषः यः अस्ति मम सहायकः अस्ति। सहायकः इति पदेन एव इष्टसिद्धिः। सहायः नाम सहकर्ता, पूर्वमुक्तमस्ति। सहायः नाम सहकर्ता, सहायः एव सहायकः। स्वार्थे कप् प्रत्ययः। यः सहायः अस्ति सः एव सहायकः। तो सहायकशब्दः निष्पन्नः अस्ति। एषः मम सहायकः, नाम सहायः अथवा सहायकः, किन्तु साहाय्यकः इति न वक्तव्यम्।
एषः मम सहायकः। तथा हि कोशः अनुप्लवः सहायश्च अनुचरोभिसरः समाः इति अमरकोशः अस्ति। तस्मात् कारणात् अयं जनः मम सहायः अस्ति इति वा अयं जनः मम सहायकः अस्ति इति वा वक्तव्यं, न तु साहाय्यकः अस्ति इति। अग्रिमं वाक्यम्। इदमपि वाक्यं बहूनां मुखात् निस्सरति, दोषपूर्णं वाक्यम्। अद्यतनं गायनम् अत्युत्तमम् आसीत्। कस्यचित् कलाविदः सङ्गीतकार्यक्रमः भवति। कार्यक्रमं गत्वा आगतः कश्चन वदति, अद्यतनं गायनम् अत्युत्तमम् आसीत्। तादृशः कार्यक्रमः दूरे तिष्ठतु। अस्माकं कार्यक्रमेषु अपि काचित् गत्वा प्रार्थनां करोति, कश्चन गत्वा प्रार्थनां गायति, अनन्तरम् एकैकः अपि तस्य अभिनन्दनं करोति, भवतः गायनम् अत्युत्तमम् आसीत्। एतद्वाक्यं प्रयुज्यते प्रायः सर्वैः। गायनम् इति न वक्तव्यं, गानम् इति वक्तव्यम्। गानम् इति वक्तव्यम्। अत्र गानक्रिया अभिप्रेता। गायनम् उत्तमम् आसीत् इति वदति खलु, तेन किम् अभिप्रेतम् इति चेत् गानक्रिया अभिप्रेता अस्ति। तन्नाम गै धातोः, गै शब्दे इति धातोः भावे ल्युट् प्रत्ययः यदा क्रियते तदा गानम् इति रूपं सिद्धं भवति। तर्हि गायनशब्दः नास्ति वा इति पृच्छ्यते चेत् अस्ति। गायनः नाम गानकर्ता। तत्र तु न्युट् च इति सूत्रेण कर्तृर्थे न्युट् प्रत्ययः। कुशलः गायकः इति तस्य अर्थः। गायक गायनौ समानार्थकौ गानकर्तारौ इत्यर्थः। अतः यदि भवद्भिः तस्य शब्दस्य प्रयोगः करणीयः एव इति इच्छा अस्ति चेत् अद्यतनः गायनः गोविन्दः इति उच्यतां। गायनः नाम गायकः। एषः उत्तमः गायनः इति प्रयोक्तुं शक्यते। एतस्य गानम् उत्तमम् आसीत्। एषः उत्तमः गायनः। अहं चिन्तयामि व्यवहारे गायनशब्दस्य परिहारः एव सुकरः। गानम् इति वयं प्रयुञ्ज्महे। गायकः इति वदामः एव। गायकस्य गानम् उत्तमम् आसीत्, तथा सुखेन प्रयोगं कर्तुं शक्नुमः। एतद्विषये जागरूकैः भवितव्यम्। अग्रिमं वाक्यमस्ति, तस्य पुस्तकस्य एका प्रतिः प्रेषणीया। इदानीं शुद्धिकौमुदी पुस्तकस्य पठनं पाठनं वा किञ्चित् प्रवर्तमानमस्ति। अतः बहवः अपेक्षां कुर्वन्ति, शुद्धिकौमुदी पुस्तकस्य एका प्रतिः प्रेष्यताम्, एका प्रतिः प्रेषणीया, मम समीपे प्रतिः नास्ति इति वाक्यस्य प्रयोगं कुर्वन्ति बहवः। न, प्रतिकृतिः इति प्रयोक्तव्यम्। शब्दान्तरं वा। प्रतिकृतिः इति एकस्तु शब्दः अस्ति। अन्यं कमपि शब्दं जानन्ति चेत् तमपि प्रयोक्तुम् अर्हन्ति। अन्यथा तु प्रतिकृतिः इति शब्दस्य प्रयोगः कर्तुं शक्यः। किमर्थम् इति चेत् प्रति इति एकम् अव्ययम्।
तस्य प्रयोगे विभक्ति प्रत्ययस्य लुक् अव्ययस्य अनन्तरं विभक्ति प्रत्ययः अपि भवति, किन्तु विभक्ति प्रत्ययस्य लुक् भवति। लुक् नाम लोपः एव। अतः विभक्ति प्रत्ययः तत्र न दृश्यते। अन्यच्च प्रतिशब्दः प्रतिकृत्यर्थे न प्रयुक्तपूर्वः अपि। पूर्वं कुत्रापि कस्मिन्नपि काव्ये प्रतिशब्दः प्रतिकृतिः इत्यर्थे प्रयुक्तः न दृश्यते। हिन्द्यादिभाषा प्रभावकारणतः एतादृशाः शब्दाः प्रयुज्यन्ते। न केवलं हिन्दीभाषा कारणतः, अस्मदादीनां मातृभाषा कारणतः अपि वयम् एतादृशप्रयोगं कुर्मः। काचित् सूचना अस्माभिः लिख्यते, एतस्याः सूचनायाः 10 प्रतयः करणीयाः, सर्वेभ्यः प्रतयः प्रेषणीयाः, प्रसारणीयाः इति वाक्यप्रयोगं वयं कुर्मः। किन्तु एषः अशुद्धप्रयोगः भवति। प्रतीतितो अव्ययम् अस्ति, अतः तस्य बहुवचनादिकं तु न भवति। प्रतिकृतिः इति शब्दः स्वीकर्तव्यः। प्रतिकृतयः 10 प्रतिकृतयः, 100 प्रतिकृतयः, यथा कथमपि प्रयोगः कर्तुं शक्यते। अतः एतस्य पुस्तकस्य एका प्रतिः प्रेषणीया इति न वक्तव्यं, प्रतिकृतिः प्रेषणीया इति वक्तव्यम्। अतः अग्रे शुद्धिकौमुद्याः अभ्यासं ये कर्तुम् इच्छन्ते संस्कृतभारत्याः कार्यालयं प्रति पत्रं लेखितुमर्हन्ति, सूचनां वा प्रेषयितुमर्हन्ति। शुद्धिकौमुदी पुस्तकस्य एका प्रतिकृतिः प्रेष्यताम् इति, न तु प्रतिः प्रेष्यताम् इति। अग्रे अस्ति अष्टावधानकार्यक्रमे पृच्छकाः विविधान् प्रश्नान् पृच्छन्ति। संस्कृतज्ञाः वयम् अष्टावधानकार्यक्रमं जानीमः एव। कश्चन अष्टावधानी भवति, यः युगपत् 8 विषयेषु अवधानं कर्तुमर्हति, सः अष्टावधानी। शतावधानिनः अपि सन्ति अस्माकं कार्यकर्तृषु। तादृशः कश्चन अष्टावधानकार्यक्रमः आसीत्। अवधानिनम् उद्दिश्य बहवः प्रश्नान् पृच्छन्ति। ये प्रश्नान् पृच्छन्ति ते उच्यन्ते पृच्छकाः। अतः वाक्यमस्ति अत्र अष्टावधानकार्यक्रमे पृच्छकाः विविधान् प्रश्नान् पृच्छन्ति। किन्तु अत्रापि दोषः अस्ति। पृच्छकाः इति प्रयोगः वरम्, पृच्छकाः इति प्रयोगः एव वरम्, उत्तमम्। नीप्सार्थकस्य पृच्छधातोः कर्तृर्थे नुलि पृच्छकः इति रूपं सिद्धं भवति। पृच्छकः इति रूपम्। अत्र सम्प्रसारणस्य न कापि प्रसक्तिः। सम्प्रसारणं भवति चेदेव पृच्छकः इति रूपं सिद्धं भवति, किन्तु सम्प्रसारणस्य प्रसक्तिः नास्ति, पृच्छकः इत्येव रूपं भवति। अतः अत्र सम्प्रसारणस्य न कापि प्रसक्तिः, अतः पृच्छकः इति रूपं न भवति। किं रूपं भवति? पृच्छकः इत्येव रूपं भवति। किन्तु केचन न वयं पृच्छकशब्दमेव इच्छामः इति केचन वदन्ति। तद्विषये ग्रन्थकारः लिखति, ये तु पृच्छधातोः नुलि पृच्छकः इति रूपं वदन्ति, एतदेव रूपम् इति ये वदन्ति, ते तु भ्रान्ताः। वर्तमाने पृच्छति इति यत् रूपं भवति तस्य सादृश्यं मनसि निधाय, पृच्छति इत्यस्ति खलु, अतः तस्य सादृश्यं मनसि निधाय
ते तादृशं रूपं वदन्ति। लटि प्रथमपुरुष एकवचने तो विकरणप्रत्ययः शः अस्ति। शः इति विकरणप्रत्ययः अस्ति। तस्य सार्वधातुकत्वं, तस्मात् निद्वद्भावः। व्याकरणस्य पारिभाषिकाः शब्दाः केचन सन्ति, सार्वधातुकमपित् इति सूत्रेण। ततः संप्रसारणं। नुल् तु आर्धधातुकम्, अतः न तस्य निद्वद्भावः, तस्मात् न संप्रसारणम्। एवम् अस्ति चेदपि केचन तु पृच्छां नाम प्रश्नं करोति इत्यस्मिन् अर्थे पृच्छा शब्दात्, पृच्छा शब्दस्तु सिद्धः अस्ति, पृच्छा शब्दात् निचि नुलि च पृच्छकः इति रूपं सिद्धं कर्तुं शक्नुमः इति वदन्ति। अतः केचन तु पृच्छा प्रश्नं करोति इत्यस्मिन् अर्थे पृच्छा शब्दात् निचि नुलि च कृते पृच्छकः इति सिद्धम् इति केचन वदन्ति। केचन वदन्ति इति एतादृशेषु ग्रन्थेषु कुत्रापि केचन वदन्ति इत्यस्ति चेत् ग्रन्थकारस्य तत्र पूर्णा सहमतिः नास्ति इत्यर्थः। तस्य आशयः अस्ति, स पूर्वमेव लिखितवान् अस्ति, पृच्छकः इति प्रयोगः वरम् इति। पृच्छकः इत्येव कश्चन प्रयोक्तुम् इच्छति चेत् करोतु नाम, किन्तु पूर्णमनसा ग्रन्थकारः नाङ्गीकरोति। तस्य दृष्ट्या तु पृच्छकः इति प्रयोगः एव वरम् इति अवगन्तव्यम् अस्माभिः। अग्रिमं वाक्यमस्ति, अद्य शारीरिकाध्यापकः अनुपस्थितः अस्ति। विद्यालयः अस्ति, विद्यालये सर्वे शिक्षकाः उपस्थिताः सन्ति किम् इति परिशीलनं क्रियमाणमस्ति। संस्कृताध्यापकः उपस्थितः, गणिताध्यापकः उपस्थितः, विज्ञानाध्यापकः उपस्थितः, शारीरिकाध्यापकः अनुपस्थितः। अत्रापि शारीरिकन शारीरकाध्यापकः, शारीरकाध्यापकः इति वा दैहिकाध्यापकः इति वा वक्तव्यम्। किमर्थम् इति चेत् शरीरस्य अयं शारीरः, ततः स्वार्थे कप्रत्ययः, शारीरः एव शारीरकः, शरीरसम्बन्धी इति अर्थः। शारीरकः अध्यापकः, शारीरकाध्यापकः इति कर्मधारयः समासः। शारीरिकः इति रूपमपि भवति, शारीरिकम् अथवा शारीरिकः इति रूपमपि सिद्धं भवति। तेन निर्वृत्तम् इत्यर्थे, शरीरेण निर्वृत्तम् इत्यर्थे ठक् प्रत्ययः भवति, ठस्य इकः भवति, तस्मात् शारीरिकपदस्य सिद्धिः भवति। किन्तु अयम् अर्थः न अभिप्रेतः। अत्र तु अभिप्रेतः अर्थः शरीरसम्बन्धी अध्यापकः, यः शरीरस्य विषये प्रशिक्षणं शिक्षणं ददाति सः अध्यापकः इति अर्थः अपेक्षितः। तस्मिन् अर्थे तु शारीरकः अध्यापकः, शारीरकाध्यापकः, अथवा शब्दान्तरम् इच्छति चेत् दैहिकाध्यापकः इति प्रयोगः करणीयः। अतः अपेक्षितस्य अर्थस्य ज्ञापनाय शारीरकपदमेव प्रयोक्तव्यम्। शारीरकीयम् इति छप्रत्ययान्तम् अपि प्रयोक्तुं शक्यं। शारीरकं तत्सम्बद्धं पुनः शारीरकीयम् इत्यपि प्रयोक्तुं शक्यं। दैहिकाध्यापकः इति प्रयोगः शोभते तराम्। तस्मिन् अर्थे भ्रान्तेः निरासाय ग्रन्थकारः एकं मार्गं सूचयति। शारीरकाध्यापकः इति वदति चेत्
कस्यचित् मनसि किमर्थं शारीरिक इति न उक्तवान् इति भ्रान्तिः भवितुमर्हति। तादृशेषु अवसरेषु दैहिकाध्यापकः इति प्रयुज्यताम् इति ग्रन्थकारः अस्मान् स्मारयति। अग्रिमं वाक्यमस्ति भवता न्यायेन मार्गेण गन्तव्यम्। न्यायेन मार्गेण गन्तव्यम्। एवं न वक्तव्यं न्याय्येन इति प्रयोक्तव्यं। न्याय्येन यकारद्वयं यत्र अस्ति तादृशं रूपं न्याय्यम् इति रूपं। न्याय्येन न्याय्येन मार्गेण महीमहीषाः। न्याय्येन मार्गेण तथा अस्ति। न्यायशब्दः पुल्लिङ्गविशिष्टः कश्चन अस्ति। लौकिकन्यायाः इति वयं प्रयुञ्ज्महे, तादृशशब्दः कश्चन अस्ति। स तु न धर्मीपरः। धर्मः धर्मी इति द्वयं भवति। कश्चन साधारणः धर्मः भवति, सः धर्मः यस्मिन् भवति सः उच्यते धर्मी इति भवति। अतः सामान्यः न्यायशब्दः यः अस्ति सः न तु धर्मीपरः। अतः तु मार्गस्य विशेषणत्वेन धर्मीपरः अर्थः अपेक्षितः। न्याय्यः मार्गः इत्यस्ति किल, यत्र न्यायसहितत्वम् अस्ति सः मार्गः इति अर्थः अपेक्षितः अस्ति। अतः न्याय्यपदं प्रयोक्तव्यम्। न्यायात् अनपेतः इत्यादयः अर्थाः भवन्ति न्याय्यपदस्य। न्यायात् अनपेतं न्यायं न त्यजति, अपरित्यक्तं। न्यायात् अनपेतम् इत्यादयः अर्थाः भवन्ति न्याय्यपदस्य। तथा हि भर्तृहरिः प्रयुङ्क्ते न्याय्यात् पथः प्रविचलन्ति पदं न धीराः। पन्थाः नाम मार्गः। कीदृशः मार्गः भवेत् इति चेत् न्याय्यः मार्गः, न्याय्यः पन्थाः भवेत् अस्माकं। ये धीराः सन्ति ते न्याय्यात् पथः, न्याय्यात् मार्गात् पदमपि न प्रविचलन्ति। न्यायात् मार्गात् इति न वक्तव्यं, न्याय्यात् मार्गात् पदमपि न प्रविचलन्ति। राजानः अपि न्याय्येन मार्गेण राज्यं परिपालयन्तु। न्याय्येन मार्गेण महीमहीषाः। लोकाः समस्ताः सुखिनो भवन्तु अस्ति किल, तत्र महीषाः न्याय्येन मार्गेण राज्यं पालयन्तु। न्याय्येन। अग्रिमं वाक्यमस्ति सः निराशया एवम् उक्तवान्। भवान् एतत् कार्यं करोतु इति कञ्चित् जनं सूचितवन्तः वयं भवामः। सः कार्यं कर्तुम् उद्युक्तः, सफलता न प्राप्ता। तदा सः वदति, तस्य विषये वदति, सः निराशतया एवम् उक्तवान्। मया कार्यं कर्तुं न शक्यते इति उक्तवान्। कथम् उक्तवान् सः? निराशया एवम् उक्तवान्। निराशया एवम् उक्तवान् इति न वक्तव्यं, निराशतया इति वक्तव्यम्। एतं दोषं वयं सर्वेपि कुर्मः एव। आशा अस्ति, सः आशया कस्यचित् मुखं पश्यति, आशया पश्यति, ततः किमपि न प्राप्यते इति भावना अस्ति चेत् किं करोति? निराशया पश्यति। आशया पश्यति, तद्वदेव निराशया दृष्टवान्। एवं वाक्यप्रयोगं कुर्मः। आशया पश्यति, आशया दृष्टवान् इति तु शुद्धमेव, किन्तु निराशया पश्यति, निराशया दृष्टवान् इति अशुद्धम्।
तत्र निराशतया इति वक्तव्यम्। निर्गता आशा यस्मात् सः निराशः। निराशः जनः। निर्गता आशा यस्मात् सः निराशः जनः भवति। निराशस्य भावः निराशता। अतः प्रकृत्यादिभ्यः उपसंख्यानम् इति तृतीयान्तस्य तस्य अन्वयः क्रियतां नाम। यदि कश्चन वदति पश्यति निराशतया पश्यति, निराशतया वदति, निराशया न वदति सः। सम्यक् अवगन्तव्यम्, एतद्विषये अवधानमपि कर्तव्यम्। सः आशया उक्तवान्, आशया वदति इति उचितः प्रयोगः, किन्तु निराशया वदति इति अनुचितः प्रयोगः। किं वक्तव्यं? निराशतया वदति, एवं वाक्यप्रयोगः करणीयः, न तु निराशया इति। अद्यतनकक्ष्याम् अत्रैव समापयामि। अग्रिमकक्षायां पुनः मिलामः। नमो नमः।